दक्षिणदिग्भागे आग्नेयप्रदेशे कृष्णाकावेर्यो मध्यदेशे समस्त देवता ब्राह्मण आर्यर सन्निधौ अस्मिन् व्यवहारिका प्रभवादि षष्टि संवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ ज्येष्ठमासे शुक्लपक्षे अष्टम्यां उत्तरानक्षत्रयुक्तायां भृगवासरायुक्तायां राजाराष्ट्र అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం అస్య యజమానస్య. అందరూ పేరు గోత్రం అనుకోండి. గోత్రస్య నామధేయస్య పత్ని సమేతస్య పుత్రస్య సపుత్రకస్య సబాంధకస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివర్ధర్థం సకల కార్య అనుకూల సిద్ధ్యర్థం శ్రీ పద్మావతి సమేత శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవ ఆచార్యముఖేన అద్య కరిష్యే. గోవింద లక్ష్మీ రమణ గోవింద. कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यर्चतार्कसदृशीं परमाङ्कसंस्थां ध्यायेद्विधीशनुतपादयुगां ಜನಿತ್ರೀಂ. ನಮಃ ಪದ್ಮಾವತ್ಯೈ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರ ಅತ್ಯಂತ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಿರುವಂತಹ ಕ್ಷೇತ್ರ. ಇಂತಹ ಕ್ಷೇತ್ರದಿಂದ ನೇರ ಪ್ರಸಾರವನ್ನು ನೋಡುವ ಭಾಗ್ಯ ಇದು ನಾವೆಲ್ಲರೂ ಪಡೆದುಕೊಂಡಂಥವರಾಗಿದ್ದೇವೆ. ಪಾಂಚರಾತ್ರ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ತಾಯಿ ಪದ್ಮಾವತಿಯಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಒಂದು ಕಡೆ ಶ್ರೀನಿವಾಸ ದೇವರು ಬಹಳ ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಅಲಂಕೃತರಾಗಿ ವಿರಾಜಿಸ್ತಾ ಇದ್ದರೆ, ಮತ್ತೊಂದು ಸಿಂಹಾಸನದಲ್ಲಿ ತಾಯಿ ಪದ್ಮಾವತಿಯಮ್ಮನವರು ಕೂಡ ಬಹಳ ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಅಲಂಕೃತರಾಗಿ ಭಕ್ತರಾದ ನಮ್ಮೆಲ್ಲರನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇದ್ದಾರೆ. ಅತ್ಯಂತ ಸುಂದರವಾದಂತಹ ಮುಖಾರವಿಂದದ ದರ್ಶನ ಭಾಗ್ಯವನ್ನು ನಮ್ಮೆಲ್ಲರಿಗೆ ನೀಡುತ್ತಾ ಇದ್ದಾರೆ. ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಬಹಳ ಶ್ರದ್ಧೆಯಿಂದ, ಭಕ್ತಿಯಿಂದ, ವಿಶ್ವಾಸದಿಂದ ತಾಯಿಯ ಈ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದೇವೆ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ, ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸ್ತಾ ಇರುವಂತಹದ್ದು. ಎಲ್ಲದಕ್ಕಿಂತ ಪೂರ್ವದಲ್ಲಿ ಬಂದ ಭಕ್ತರೇನಿದ್ದಾರೆ, ಸಾಕ್ಷಾತ್ತು ಆ ತಿರುಮಲ ಸ್ವಾಮಿಯ ಅತ್ಯಂತ ಪ್ರೀತಿಗೆ ಪಾತ್ರಳಾದಂತಹ ತಾಯಿಯ ಸನ್ನಿಧಾನಕ್ಕೆ ತಿರುಚಾನೂರಿಗೆ ಬಂದು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡಂತಹ ಭಕ್ತರೇನಿದ್ದಾರೆ, ಅಂತಹ ಆ ಭಕ್ತರಿಗೆ ಮೊಟ್ಟ ಮೊದಲಿಗೇನೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ್ದಾರೆ ತಾಯಿಯ ಈ ಉತ್ಸವದಲ್ಲಿ. ಅದಾದ ನಂತರ 1 ಗಂಟೆಯ ಕಾಲ ಪೂರ್ಣವಾಗಿ ತಾಯಿಯ ಸ್ಮರಣೆಯಲ್ಲಿ ಇರುವಂತೆ ತಿಳಿಸಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದು. ಇಂತಹ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿ ಎನ್ನತಕ್ಕಂತಹ ಫಲವುಳ್ಳಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮ ಆರಂಭಗೊಂಡಿದೆ. ಇದಾದ ನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮದ ನಂತರ ರಕ್ಷಾಬಂಧನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವಿರುತ್ತದೆ. ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಹಾಗೆ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟುತ್ತಾರೆ. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡ್ತಕ್ಕಂಥದ್ದು. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ತಾಯಿಯ ಉತ್ಸವವನ್ನು ನಡೆಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ಅದಾದ ನಂತರ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ತೆಂಗಿನಕಾಯನ್ನು ಇರಿಸಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ಸ್ವಾಮಿಗೂ ತಾಯಿಗೂ ಅರ್ಪಿಸಿ ಆ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಅರ್ಪಿಸುವಂತಹದ್ದು. ಅದಾದ ನಂತರ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡ್ತಾರೆ. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯ ನಂತರ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವಿರುತ್ತದೆ. ಅದನ್ನು ವೀಕ್ಷಿಸುತ್ತೇವೆ ನಾವೆಲ್ಲರೂ ಕೂಡ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ. ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣ, ಕರ್ಪೂರ ನೀರಾಜನಾದಿ ಕೈಂಕರ್ಯಗಳನ್ನು ನಾವು ವೀಕ್ಷಿಸಲಿದ್ದೇವೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ತಾಯಿಯ ಸೇವೆಯಲ್ಲಿ ನಿಮಗ್ನರಾಗಿರುತ್ತಾರೆ. ಆ ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ಸ್ತುತಿಸ್ತಾ ಇರ್ತಾರೆ. ಆ ವೇದ ಪಾರಾಯಣ ರೂಪವಾದ ಸೇವೆಯನ್ನು ಕೇಳುವ ಭಾಗ್ಯ ನಾವು ಕೂಡ ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಆದ್ದರಿಂದ ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯರಾಗೋಣ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಪೂರ್ಣ ಅನುಗ್ರಹಕ್ಕೆ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾತ್ರರಾಗೋಣ. ಪದ್ಮಪ್ರಿಯೆ ಪದ್ಮಿನಿ ಪದ್ಮಹಸ್ತೆ ಪದ್ಮಾಲಯೇ ಪದ್ಮದಳಾಯತಾಕ್ಷಿ ವಿಶ್ವಪ್ರಿಯೆ ವಿಷ್ಣು ಮನೋನುಕೂಲೆ ತ್ವತ್ಪಾದ ಪದ್ಮಂ ಮಯಿ ಸನ್ನಿಧತ್ವ. ಆ ವಿಷ್ಣುವಿನ ಮನಸ್ಸಿಗೆ ಅನುಕೂಲವಾಗಿ ನಡೆದುಕೊಳ್ಳತಕ್ಕಂತಹ, ಲೋಕ ಕಲ್ಯಾಣ ಕಾರ್ಯದಲ್ಲಿ ನಿರತಳಾಗಿರತಕ್ಕಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಶರಣು ಹೊಂದುತ್ತಾ ಇದ್ದೇವೆ. ಆ ತಾಯಿಯೇ ನಮ್ಮೆಲ್ಲರನ್ನ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ತತ್ವಜ್ಞಾನವನ್ನು ನೀಡಿ ರಕ್ಷಿಸುವಂತಹ ಮಾರ್ಗ. ತಾಯಿಯನ್ನು ಆಶ್ರಯಿಸಿ ಧನ್ಯರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. पुरण्यं दञ्जनाौ अनु तं वारुणपश्यति देव्याध्वर्यो आगतग्रदेन सूर्यत्वजा मद्वा यज्ञग्रथमं जाते तं प्रत्नथायं वेणश्चोदयच्छिद्रं देवानाम् आनैलाभिर्विदधे दत्तविश्वानारस्य पिता देवजेतु अपयथा युवानो मत्सदानो विश्वं जगादपि पित्रेवानीषा यदुद्गच्छा मित्रगन्नुदगाभिसूर्य सर्वं तदेन्द्रदेवते तरणर्विश्वदर्सतो ज्योतिष्कृतादिसूर्य विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं नन्माहित्वं मध्यागतोर्वितदग्धसञ्जाभार यदेतयुक्तहरितसदत्तदाद्रात्रिवादत्तनुते सिमस्मै तन्मित्रस्य वरुणस्य विदक्ष सूर्यो रूपं गणते द्योरूपस्ते अनन्तमन्यन्द्रसादस्य पादकष्टमन्यन्धरितः सम्भरन्ते भन्महादिसूर्यबलादित्यमहासि महस्ते सतो माहिमापानस्य तेद्धदेव महासि वत्सोर्यस्रवाद महाआज तत्र देव महाआसि अन्नादेवानामधुर्यप्रोहिता विभज्य दरदाभ्यं राजन्तयव सूर्यं विश्वेन्द्रस्य पक्षत सोऽनुजाते जनामान ओजसा प्रतिभागं न देदिमा अद्यादेवा उदित सूर्यस्य नरग्गासप्रभृता नरावद्यात् तन्नो मित्रो वरुणो मामहन्तमदे दश्यन्त पृथिवेव तद्यौः आकृष्टेन रजत वर्तमानो निवेशयन्नमतं मर्त्यञ्च हिरण्यजेन सवितारथेन देवो याति भुवनानि पश्यन् समास्त्वाग्निऋतवो वृद्धयन्त संवत्सरारिषायो जाने सत्य सन्धिव्येन दिदिहिरोचनेन विश्वाबाहि प्रतिसच्चतस्रः सञ्जयद्दस्वाग्ने प्रजाबोधयैनमुच्चादिष्टमहते सौभागाय आचार्यदपदत्तादे अग्ने ब्रह्माणस्ते ससः सन्तु मान्ये वामग्ने वनते ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः। सपत्नानो अभिमादतिच्छस्वे गजेदाहक्यप्रायच्छन् इहैवाग्ने अधेदारजारजं मात्वा निक्रन् पूर्वजतो निकारिणाः क्षत्रमग्ने सुयमामत्ततुभ्यापसत्ता वर्धतान्ते अनुष्ठुतः क्षत्रेणाग्ने स्वायस्सग्गरा विश्वमित्रेणाग्ने मित्रधेजयतस्व स जातानां मध्यमस्ताय धिराज्ञामग्ने विहव्यो दिदिह अतनिहो अतिश्रद्धा च चत्यमत्तरातिमग्ने विश्वाह्यग्ने दुरितादगच्छ्वाता त्वं भ्यग् सकवीरग्रजिन्दाः अनादृश्यो जातवेदा अनुष्ठुतो विरालग्ने क्षत्रवृद्धिदिह विश्वास प्रमुञ्जन्मानुषैर्भयशिवाभिरद्यपरे पाहिनो हृदे बृहस्पते दवितर्भोदयेनङ्गसग्गधीतं जिच्छन्तराङ्गसग्गधीषाधि अर्धयेनं महते सौभागाय विश्वाय नमनो मदन्तु देवाः अमुत्र भूयातदयद्यमस्य बृहस्पते अभिधस्ते रमुञ्जः प्रत्योगतामस्विरा मृत्युमस्माद्देवानामग्ने पिषजातसेभिः उद्गयन्तमासस्वरिः पश्यन्त उत्तारम् एवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् आनो भद्रा कथा भोजन्त विश्वतो तब्दासो अपारेतादुद्भिदाः देवानो यदा सतमिन्द्वृद्धे अतन्न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासो मतर्रोजो यतां देवानाङ्गरातिरभिनो निवर्तताम् देवानाङ्गदक्षमुपादेति मा वयं देवानाय प्रतिरन्त जीवते तान् पूर्वजनविदाहुमहे वयं भगं मित्रमदेतिं दक्षमश्रुतम् अर्यमणं वरुणङ्गसोमामस्विरा सरस्वतेरस्वभगमयस्करत् तन्नो वातो मयो भुवात् भेषजं तन्माता पृथिवी तत्पिताद्यौः तद्भ्रावानः सोमसुतो मयो भुवत्तदस्विरादुरतं दृष्ट्यायुवं तमेधानं जगातत्तत्तुषत्पदं धयञ्जन्नमवाचे ओमहे वयं भूषाणो यथा वेदसामसद्वृध रक्षिता पायुरदब्धस्वस्तय स्वस्तिरयन्द्रो वृद्धस्रावा स्वस्तिरं पूषा विश्ववेदाः स्वस्तिरस्ताक्षो अरिष्टनेम स्वस्तिनो बृहस्पतिर्दधातु विषादस्वामृतपृस्ते मातरः शुभयावानो विदधे जग्मायः अग्निजग्वामनाभः शूरादक्षसो विश्वेनो देवा अवसागमण्यः भद्रं कर्णे विशृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्त्वष्टवाङ्गस्तनोभिर्व्यासेम देवहितं यदायुः अजमन्न शरदो अन्ते देवा यत्रानच्चक्राजरथं तनूनाम् पुत्रायो यत्रा पितरो भवन्ति वानो मद्यारेर्षतायुर्गन्तोः अदेतिद्यौरदेतिरन्तरिक्षमदेतरमाता च पिता च पुत्रः विश्वे देवा अदेतिः पञ्चजना अदेतिर्जातमदेतिर्जनित्वम् ऋचं वाचं प्रपद्ये मनो यज प्रपद्ये सामप्राणं प्रपद्ये चक्षुश्रोत्रं प्रपद्ये वागोजस्य गोजमयि प्राणापानौ अन्माच्छिद्रं चक्षुषो गदायस्य मनासो वाते तृण्णं बृहस्पतिर्मेतद्ददातु सन्नो भवतु भुवानस्तयस्पतेः। कया नच्छित्र आभोवधूते सदा वृधः सखा कया चष्टया वृदा कस्त्वा सत्यो मदानां मग्गदुष्टो मच्छतं दादः ऋग्लादे दारुदेवसौ अभेषणः नामभिता चारित्रेणां सतं भावास्योतिभिः कया त्वन्नाभूत्याभिप्रमन्दसे वृषन् कया स्तोतृभ्याभर इन्द्रो विश्वश्च राजति सन्नोऽस्त्वधिपते संचतुष्पदे सन्नो मित्रः संवरो नः सन्नो भवत्तुर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णोरुक्रमः। तन्नो वातः पवताङ्गन्नस्तपद सूर्याः सन्नकणिकतद्देव पर्जन्यो अभिवर्षतु। अहानि सम्भावन्तु नः सङ्गरात्रिप्रतिधीयत सन्नायन्द्राग्ने भावतामवोभिः सन्नयन्द्रावरो नारातः ओम्या सन्नायन्द्राभूषणा वाजादादौ समिन्द्रा सोमापिताय संयोः तन्नो देवेरभिष्टाय वो भवन्तु पेतये संयोरभिश्रावन्तु नः शोना पृथिविनो भवानक्षरा निवेशानि इच्छानः सर्वासप्रधाः आपोहिष्टामायो भुवस्ताना ऊर्जे दधातन महेरणाय चक्षते यो वः शिवदामोरधस्तस्य भाजयते गणाः कुशतेरेव मातराः तस्मा अरङ्गमामभोजस्य क्षयाय जन्वाथ आपो जनयाता जनः यो शान्तिरन्तरिक्षान्तिपृथिवेदान्तिरापच्चान्तिरोषादयच्चान्तेः वनस्पतायच्चान्तिश्चान्तिरेव शान्तेः दृग्धामामित्रस्यामाचक्षुषा सर्वाणि भूतानि समेक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समेक्ष मित्रस्य चक्षुषा समेक्षामहे। दृग्धामा जोक्ते सन्द्रते देव्यासं जोक्ते सन्द्रते देव्यासं नमस्ते हरसे सोजषे नमस्ते अच्छुक्षिषे अन्याङ्गस्ते अस्मत्तापन्त हेतयः पावको अस्मभ्यग् शिवो भव नमस्ते अस्य विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्य यतस्त्वः समीहासे यतो यतः समीहासे ततो नो अभायं कुरु सन्नः कुरु प्रजाभ्यो भायन्न पशुभ्यः सुमित्र्या न आपवोषादयः सन्ततरमित्र्यात् तस्मै सन्तो योऽस्मान् द्वेष्टयं च भजं दिष्मः तच्चक्षुर्देवहेतं पुरस्ताच्छुक्रमुच्चरात् पश्येम शरदः शतं जीवेम शरदः शतज्ञ षडोजाम शरदः शतम् समिन्धो अञ्जन्गतारं मतीनां घृतमग्ने मधुमत्पिन्वमानः वाजीवहन् वाजनं जातवेदो देवानां वक्षिप्रयमातदस्तम् घृतेनाञ्जान् सम्पतो देवजानान् प्रजानन् वाज्यभ्येत देवान् अनुत्वा सप्ते प्रतिशस्सचन्दाङ्गस्वधामत्वं यजमानाय देहि एषच्च वाजन्नादुच्चासुमेञ्चत्सप्ते अग्निष्ट्वा देवैर्वसुभिश्चोषाप्रीतं वह्निं वहतु जातवेदाः तीर्णं वर्गसृष्टस्य तीर्णं वर्ग समिद्धो अञ्जन्गतारं मतीनां घृतमग्ने मधुमत्पिन्वमानः आजीवहन् वाजनं जातवेदो देवानां वक्षिप्रयमातदस्थम् घृतेनाञ्जन् सम्पतो देवजानान् प्रजानन् वाज्यप्येत देवान् अनुत्वा तप्ते प्रतिशस्सचन्दाङ्गस्वधामस्मै यजमानाय देहि एढ्यश्चाशवन्दश्च वाजन्नादुच्चाच मेञ्चच्च सप्ते अग्निष्ट्वा देवैर्वसुभिश्चोषा अप्रीतं वह्निं वहत जातवेदाः तीर्णं वर्गसृष्टस्य सजोषास्योनं कृण्वानासु विदधातु एतावो वः विश्वरोपा विपक्षो विश्रयमाना उदातैः विश्वासते कवटः शुम्भमानाद्वारो देवेषु प्रायणा भवन्तु अन्तरामित्रावरो नाचरन्ते मुखं यज्ञानामभिसंविधाने शासावाग्सुकिरण्यसो शल्परदश्चयो नायकसा दयामि। प्रथमा वाग्धरथिना सुवर्णा देवो पश्यन्तौ भुवनानि विश्वा अपि प्रयं शोदना वाम्मिमानाहोता राज्योतिप्रदिशा आदित्यैर्नो भारते भक्तयज्ञसरस्वते सह रुद्रैर्न आवेद लोपाहूतावसभिस्सजोषा यज्ञन्नो देवे रमते दत्ता तुष्टा वीरं देवकामं जजानत्तुष्टुरर्वा आजायत आसुरस्वाह तुष्टेदं विश्वं भुवानं जजानवः कर्तारामहे यक्षिहोतः अश्वगतेनत्मन्यासमग्ध उपादेवारुदधपातायेतो वनस्पतिर्देवलोकं प्राजानन्नग्निना हव्यास्वादितानि वक्षत प्रजापतेस्तपासा वावृधानः सद्यो जातो दादिषे यज्ञमग्ने स्वाहा आगतेन अभिषा पुरोगाजायिधाद्य अभिराजन्तु देवाः केतं कृण्वन्ना केतवे पेशो मर्या अपेशसे समषद्भिरजायथाः। हेमोदस्यैव भवति प्रत्येकं यद्धर्मे याते समदामुपस्थे अनाविद्धया तन्वालयत्वद्वा वर्माणो महिमा पेवर्तो धन्वानाका धन्वाना जिञ्जायेम धन्वाना तीव्राः समदो जयेम धनः शत्रोरपकामं कृणोति धन्वाना सर्वा प्रतिशो जयेम ते आचरन्ते समाने वजोषामा ते वा पुत्रं बिभृतामुपस्थे अपशत्रोऽन्विद्यताङ्गसंविधाने आत्नेयमे विस्फुरन्ते अमित्रान् वक्षन्ते वेदागाने गन्ध्यकर्णं प्रियगायं परिरस्वजान योषे एव सन्ते विततादितन्वन्ध्या इयग् समाने पारयन्ते अहेरिव भोगे पर्येति बाहुं जाजाहेतिं वारिबाधमानः अस्तग्नो विश्वावयुनानि विद्वान् पुमान् पुमाग् सम्परे पाद विश्वतः भग्वेनां पिता भगुरस्य पुत्रस्य समानावगत्य इषतिः सङ्ख्याप्रदानात् सर्वा अपृष्ठेण नद्धोदयति प्रसूतः सुपर्णं वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा प्रसूत यत्र नरः सञ्च विचद्रवन्ति तत्रास्त्वं भ्रमिषावः सर्मा यज्ञसन् वनस्पते वीड्वं गोहि भूजा अस्मः शाखा प्रतरानस्य वीराः गोभिः सन्नद्धोऽसि वेलयस्त्वास्ताता ते एदयतु जयत्वानि तते तिष्ठन्नयति वाजनः पुरो यत्र यत्र कामजाते जुषारतिः अभिसूनां महिमानं पनायतमनः पश्चादनो यच्छन्ते रस्मजाः। सेनस्य पक्षारणस्य बाहो वस्तुत्यं महे जातन्ते अर्वन् यमेन धत्तं पश्चार्धपूर्णा पुरस्तादुन्मध्यतः पौर्णमासी चिगाया तस्याहं देवा अठितं वसन्त उत्तमेनाक इह मादयन्ताम् यत्ते देवा अदधुर्भागधेज ममावास्ये सम्पसन्तो महित्वा सा नो यज्ञं विपरिहि विश्ववारे रगिन्नो धैर्यहृभगे सुवीरम् निवेशने सङ्गमने वसूनां विश्वारूपाणि वसूहुण्या वेशयन्ति सहस्रपोषको सुभकारराणासान आगन्वत्यसा संविधाना अग्निशोमो प्रथमो वीर्येण वसूहं रुद्रानादित्यानिहजिन्वतम् माध्यकं हि पौर्णमासञ्जुषेधां ब्रह्मणा वृद्धो सुकृतेन साता वसात्मभ्यको सह वीरागो रगिन्निगच्छतम् आदित्याश्चाङ्गिरसश्चाग्नेनादधत तेतृसपूर्णमासौ प्रैप्सन्तेषामङ्गिरसा अङ्गिरसागो हविरासीरसादित्या एतो होमावपश्चन्दावजहोत्ततो वीतेतृसपूर्णमासौ पूर्व आलभन्त्यतृसपूर्णमासा वालभमान एतो होमो पुरस्ताज्जुहुजात् साक्षादेव तृसपूर्णमासा वालभते ब्रह्मवादिनो वदन्ति सत्त्वेतृसपूर्णमासा वालभेत येनयोर्लोमञ्च प्रतिलोमञ्च विद्यादित्यमावास्याजा ऊर्ध्वं पौर्णमास्ये प्रति तत्प्रतिलोमं यत्पौर्णमासीं पूर्वामालभेत प्रतिलोममेनावालभेता मम पक्षीयमानमन्वपक्षीयेत सारस्वतो होमो पुरस्ताज्युगजातमावास्याभि सरस्वत्यनुलोममेवेन वालभते मुमाप्यायमानमन्वाप्यागत आज्ञावैष्णवमेकादशकपालं पुरस्तान्नत्वपेत् सरस्वती सदगो सरस्वते। द्वादशकपालं यदाहज्ञेजो भवत्यक्षुर्वीगच्छ मुखं गच्छ मुखमेवर्ध्यं पुरस्ताः धत्ते गत्वैः नवो भवति यज्ञो वै विष्णुर्यज्ञमेवारभ्य प्रतनुते सरस्वती सरस्भवति सरस्वते द्वादशकपालो मावास्या वै सरस्वती पूर्णमादः साक्षादारभतरत्नोत्याभ्य द्वादशकपालः सरस्वते भवति मिथुनत्वाय प्रजात्यै मिथुनो गावो दक्षिणा समृद्धि विषयो वा इन्द्रं प्रत्यक्षं वजिष्ठ प्रत्यक्षमपश्यते सोऽब्रवीत् ब्राह्मणं ते वक्ष्यामि कथा त्वत्पुरोहिता प्रजा प्रतिनित्यन्तेऽथ मेतरेभ्य ऋषिभ्यो मा प्रवोचगिति तस्मा एतान् स्तोमभागानब्रवीत् ततो वसिष्ठपुरोहिता प्रजा प्राजागिन्द्रतस्माहत्वा जिष्ठो ब्रह्माकार्यप्रैव जागते तत्प्रतिक्षजा यत्त्वाक्षगं जिन्वेत्याह देवावीक्षयो देवेभ्य एव गत्यं प्राह प्रेतिरसि धर्मागत्वा सन्मञ्जिन्वेत्याह मनुष्या वै धर्मो मनुष्येभ्य एव यज्ञं प्राहान्वितिरसि दिवेत्वा दिवं जिन्वेत्याहैभ्य एव लोकेभ्यो यज्ञं प्राह विट्टं भवति विट्टित्वा विट्टिं जिन्वेत्याह विट्टिमेवावरुन्धे प्रवास्तुर्वासीत्याह विषणत्वाजो जगतिवसुभ्यस्त्वा जिन्वेत्याहाट्टो वसव एकादशरुद्राः। द्वादशाक्षरा जगति प्रजापतिर् एतावन्तो वै देवास्तेभ्य एव यज्ञं राहुजोषि पितृभ्यस्त्वा पितॄन् जिन्वेत्याह देवानेव पितॄन् सन्तनोति प्रजाभ्यस्त्वा प्रजा जिन्वेत्याह प्रजा एव वसून् सन्तनोति पृथगादादिपतिभ्यस्त्वा वसून् जिन्वेत्याह। प्रजा एव पशून् सन्तनोतिरेव तत्रोषधीभ्यस्तोषधी चिन्वेत्याहौषधीष्वेव अभिजितयुक्तग्रावेन्द्रागत्वेन्द्रं चिन्वेत्याह अभिजित्या अधिपतिरिति प्राणागत्वा प्राणं चिन्वेत्याह। मुद्रादुतवावृषात् शयनस्य पक्षारणस्य बाहो पद्यं महे जातन्ते अर्वन् यमेन दत्तं दतये नमायनगिन्द्रायनं प्रथमो अद्य गन्धर्वशरथनामा गृह्णाशोरादस्वं वसवो निरादष्ट चेयमोऽस्य आदित्यो अर्वण्णचित्रतो हुक्येन व्रतेन अशिशोमेन समया विवृत्ताकुस्ते त्रीणि दिविबन्धनानि त्रीणि ताहुर्दिविबन्धनानि त्रीण्यप्सु त्रीण्यन्तस्य मुद्रे ते वामे वरोणच्छन् सर्वन्यत्र आदाहुः परमं जनित्रम् माते वाजन्नवमार्जनानि मा सफनाग्रसनुतरुनिधाना अत्र आदे भद्रारासना आपस्य मदश्च याभिरक्षन्ति गोपाः आत्मानं ते मनसाराधजनामवो दिवा पतयन्तं पतङ्गं शिरो अपश्यं पतिभिः सुगेभिररेणभिर्जगामानं पतत्रि अत्र ते रूपमुत्तममापश्यं जगेशमानमिष आपदे गोः यदा ते मत्तो अनुभोगमानुलादिग्गदिष्टवोषधिरजीगः अनुत्वारथो अनुमर्यो अर्वन्नगावो न भगकनीनाम् अनुव्राता आदच्छवा सख्यमे यरणो देवा मामिरे वीर्यन्ते हिरण्यशृङ्गो योऽस्य पादमनोजवारयन्द्र आसीत् देवा यदस्य विरद्यमाजन्यो अर्वन्तं प्रथमो अद्य तिष्ठते ईर्मान्तादस्यलेकमध्यमादस्सग्धसोरानाथो दिव्यासो अत्याह अग्नसा एव श्रेणसो जातन्ते अजताक्षेषद्दिव्यमद्ममश्वाः तव शरीरं पदयष्ट्वर्वन्तवाजित्तं वाताय भद्रजेमान् तव शृङ्गानविष्टेता पुरुत्रारण्येषजर्भुरानाचवन्ते उपप्राघाच्च सानं वाञ्जर्वा देवद्रे च मनासादीद्यानः अजः पुरोणे जतेनाभिरस्यानो पश्चात् कवयो यन्तिरेभाः उपप्रागात् परमं यत्तदस्तमर्वाौ अच्छा पितरं मातरं च अद्या देवाञ्ज्येष्ठातमो गम्या अथाथ अस्ते दाशुषे वार्याणि समिद्धो अद्य मनोषो दुरोणे देवो देवान्यादति जातवेदः आचवः मित्रमगच्छ गित्वान्तन्दोतः कविराशि प्रचेताः तनो नपात्पतरतश्चयानान्मध्वा समञ्जन् स्वादयासु जिह्वा मन्मानदेवहृदयज्ञवृन्दन्ते वक्त्रा च कुणुग्यध्वरन्नाः नरासग्गतश्च महिमानामेषामुपस्तोषामयतस्या यज्ञैः ये सुकदा वस्तु च योदयन्ता स्वतन्त्र देवा उभयानि हव्या आजिह्वा आनयेढ्यो वन्दच्चाजाज्ञवसो विश्वदोषाः त्वं देवानामजयक्वहोताथयेनाञ्जक्षेषितो यजेयान् प्राचीनं वर्गे प्रदिशा पृथिव्यावस्तोरस्यावृज्यते अग्रे अह्नां यो प्रदते वितरं वरेयो देवेभ्यो अतितयस्योनं हितस्वतेरुर्विया विश्रायन्तां पतिभ्यो रजनाय शुम्भामानाः देवी अद्वारो प्रगतेरविश्वमन्वा देवेभ्यो भुवदसु प्राजनाः आसुष्वजन्ते यजते उपाके उषासानत्ता सदतान्योनौ दिव्ये योषाने प्रगते सोरक्मे अधिश्रयज्ञक्रपि सन्तदाने देव्या होतारा प्रथमा सुवाचा विमाना यज्ञं मनोषो यजध्यै प्रचोदयन्ता विदधेषुकारो प्राचीनं ज्योतिप्रदिशा आदिसन्ता आदित्यैर्नो भारते वष्टयज्ञसरस्वते सह रुद्रैर्न आवेद लोप उतावसभिस्तजोषा यज्ञन्नो देवेरमुतेरदत्ता तुष्टा वीरं देवकामं जजानत्तोट्टुर्वाजायताधुरस्वाहा। तुष्टेदं विश्वं भुवानं जजानवः कर्तारामहयक्षिहोतः स्वगतेनत्मन्यातमक्त उपादेवारदसपातयेत वनस्पतिर्देवलोकं प्राजानन्नग्निना हव्यास्वादिताने वक्षत प्रजापतेस्तपाता वा वृदानं सद्यो जातो दादिटे यज्ञमग्ने स्वाहागतेन अविषा पुरोगायायुधाद्या अविरादन्तु देवाः। अग्नये गायत्रा यत्र वृतैराथं तराजाट्टाकापालयन्द्रायत्रैष्टोपायपञ्चदशाय पार्हादायेकादशकपालो विश्वेभ्यो देवेभ्यो जागतेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुण ध्यामानुष्टुपाभ्यामेकविग्रहाभ्यां वैराजाभ्याम् अयस्या बृहस्पताये पान्ताय प्रणवाजादाक्वराजा जरुच्च मित्र ओष्णे आयत्र यत्र गदाय रैवताय द्वादशकपालप्राजापत्यचरुरजित्यै विष्णोपत्ने जरुरग्नय वैश्वानराजद्वादशकपालो नो मध्या अष्टाकपालः आग्नेयकृष्णङ्घ्रे वत्सारस्वते मेषे बभ्रसौम्यपोष्टस्यामच्चेतभिष्टो भारगस्पत्यशिल्पो वैश्वदेवः ऐन्द्र अरुणो मारुतः कल्माष ऐन्द्राग्नसग्रहेतो दूरामस्यामित्रो वारुणकृष्णयकादति पात्रे स्वाहा। अग्नयने कपते रोहिताञ्चरणत्वानदोरामोदामित्रो नौराजतनाभिवैश्वदेवोऽपि सङ्गो परौ मारुतः कल्माषाग्नेयकृष्णो दत्तारस्वते मे देवारुणप्ये स्वाहा। वैश्वानागमत्यपन्नभितपन्न रोचनो रोचमानः शोभनः शोभमानः कल्याणः। వనిత భాగ్యంబు దేవర చిత్తము మాకు పనిగాదు ఇంక నీ పాదంబులానా. వనిత భాగ్యంబు దేవర చిత్తము మాకు పనిగాదు ఇంక నీ పాదంబులానా. అడబాల సతి బోనమారగించు మటంచు బడి బడిని కడు విన్నపము సేయగా. అడబాల సతి బోనమారగించు మటంచు బడి బడిని కడు విన్నపము సేయగా. ఉడుగని పరాకుతో నుండి నెచ్చలి మీద, ఉడుగని పరాకుతో నుండి నెచ్చలి మీద బడలి ఒరగినది నీ పాదంబులానా. వనిత భాగ్యంబు దేవర చిత్తము మాకు పనిగాదు ఇంక నీ పాదంబులానా. అడపంబు సతి వీడేమవధరింపు మటంచు అడరి కపురపు పలుకందీయగా. అడపంబు సతి వీడేమవధరింపు మటంచు అడరి కపురపు పలుకందీయగా. కడకంట చూడదిదే కాతాళము మరపో, కడకంట చూడదిదే కాతాళము. ओम अग्निना देवेन वृतनाजगामिगाकत्रेण छन्दसा त्रिवृता स्तोमेन रथन्तरेण साम्ना वषट्कारेण वज्रेण पूर्वजान् भ्रातृव्याणधरान् बाधया नवीनान् बाधे प्रत्येनान्नुदेत्पिंशतेऽस्मिन् भूमिलोके योऽस्मान् वेट्टि किञ्च भगन् विष्णो विष्णोक्रमेणात्येनान् क्रामामीन्द्रेण देवेन पृतनाजगामित्रेट्टिभेन छन्दसा पञ्चरथेन स्तोमेन बृहता साम्ना वषट्कारेण वज्रेण सखजान् विश्वेभिर्देवेभिः पृतनाजगामि जागतेन छन्दसा सप्तरथेन स्तोमेन वामदेव्येन साम्ना वषट्कारेण वज्रेण अपरजानिन्द्रेण सखिजो भजगोसा सख्यामपृतन्यतः नन्दो वृत्राण्यप्रति यत्ते अग्ने ते तस्तेनाहं ते तस्वी भूजा सङ्गत्ये अग्ने वर्चस्तेनाहं वर्चस्वी भूजा सङ्गत्ये अग्ने हरस्तेनाहगो हरस्वी भूजासम् ये देवागत्य हनुगत्यमुषप्रसूजा मध्यासते अग्निर्मातेभ्यो रक्षतु गच्छेम सुकृतो भजां आगन्ममित्रावरुणावरेण्या रात्रीणां भागो युवयोर्यो अस्ति भागं गृह्णानाः सुगतस्य लोके तृतीये पृष्ठे अधिरोदने दिवः ये देवागत्य हनोगत्यमुषोऽन्तरिक्षे ध्यासते वायुर्मातेभ्यो रक्षतु गच्छेम सुकृतो भजम् यास्ते रात्रीस्तविदत्य भजानीरन्तरात्या वा पृथिवी दिगन्ति गृहीत्य सर्वैः प्रजयान्वक्ते सुवोरुहाणात्रतारजाकुंसि ये देवागत्य हनोगत्यमुषो दिव्यध्यासते सूर्यो मातेभ्यो रक्षतु गच्छेम सुकृतो भजम् येनेन्द्रागतमफलप्रजाकस्तुत्तमेन हविषा जातवेदः तेनाहक्ते त्वमूता वर्धये मगोणजातानागश्रेष्ठ आधेख्येनम् यज्ञहनो वीदेवागत्यमुषस्सन्तु केषु लोकेष्वासत आददानाभिमत्थानाजोटदातियोगिततेजस्या ये देवागत्य हनो यमणपृथिव्यामध्यादुतेजे हन्तरिक्षे ये दिवीत्या हेमानेव लोकाकस्तीत्वा स्वगृहः समसुत्वभर्तल्लोकमेत्यपवी सोमेने जानाद्देवता अस्य यज्ञस्य क्रामञ्चाख्येजं पञ्चकपालपदवसानेकन्निर्विभेदज्ञः सर्वा देवताः पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः। नारायणाय विद्महे वासुदेवाय धीमहि प्रचोदयात् स्वाहा।